कमला प्रोक्ता चतुर्थं लोकसुन्दरी। पञ्चमां विष्णुपत्नीं च षष्ठं स्यात् वैष्णवी तथा। सप्तमं तु वरारोहा अष्टमं हरिवल्लभा। नवमं शार्ङ्गिणी प्रोक्ता दशमं देवदेविका। एकादशं तु लक्ष्मी स्यात् द्वादशं श्रीहरिप्रिया। श्रीपद्मा कमला मुकुन्द महिषी लक्ष्मी स्त्रीलोकेश्वरी। मा क्षीराब्धिसुता विरिञ्चि जननी विद्या सरोजासना। सर्वाभीष्टफलप्रदेति सततं नामानि ये द्वादश। प्रातः शुद्धतरा पठन्ति सततं सर्वान् लभन्ते शुभान्। भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहम्। काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ। इति श्रीभद्रलक्ष्मीस्तवम्।